सत्यं वस्मि स्वाहा ब्रह्माम् अवधवक्तारो अवश्रोतारो अवधातारम् अवधानमवशिषं स्वाहा अवपरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवचोर्ध्वात्ताद् अवधरात्ताद् सर्वतो मां पाहि पाहि समन्तात् स्वाहा त्वमानमयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदं दत्तो जागते सर्वं जगदं त्वस्तस्तिष्ठते सर्वं जगदं त्वयमेष्टते सर्वं जगदं त्वयप्रत्येते त्वं भूमिरापो नभः त्वं चत्वारि वाक्पदानि स्वाहा त्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितो च नित्यं स्वाहा शक्तित्रया त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरं स्वाहा